मूकपञ्चशति कटाक्षशतकम्। त्र्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमि रङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणबूभृतस्ते। वागीश्वरी सहचरी नियमेन लक्ष्मीर्भूर्वल्लरी वशकरी भुवनानि गेहं रूपं त्रिलोकनयनामृतमम्ब तेषां कामाक्षि येषु तव वीक्षणपारतन्त्री। माहेश्वरं झटिति मानसमीनमम्बा कामाक्षि धैर्यजलधौ सुतरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन कुसुमायुधदाशकोऽसौ। उन्मध्यबोधकमलाकरमम्बजाड्या स्तम्भे रमं मम मनो विपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन। उद्वेलितस्तबकितैर्ललितैर्विलासैरुत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः। स्नेहार्द्रितां विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुरसौधुनीते कामाक्षि तावककटाक्षकृपाणवल्लीम्। श्रौतिं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिर्मार्गगामी कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः। नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीपनिवासलोलं प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किनुन्तव काळिमसम्प्रदायम्। भ्रान्त्वा मुहुस्त्वबकितस्मितफेनराशौ कामाक्षि वक्त्ररुचिसञ्चय वारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मी रालम्भ्य देवि तव मन्दमपाङ्गसेतुम्। श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितमेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा च कोरैः। कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगदीषु पूर्वा मन्यत्रिनेत्रसुलभं तु हिनाद्रिकन्ये। धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः। आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षण मात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वर्णमाल्यवती वृणीते। कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्री मन्यस्तु सन्ततरुचिं प्रकटीकरोति। सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसादा साहाय्यकेन विचरन्न प्रवर्गमार्गे संसारपङ्कनिचयेन पतत्यमून्ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम्। कामाक्षि कार्ष्ण्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः। नैर्मल्यमन्वहमनञ्जनताञ्च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति। मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवाळरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कथं मुद्यानमम्ब करुणा हरिणेक्षणायाः। कामाक्षि तावककटाक्षमहेन्द्रनीला सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्री नीराजनोत्सवतरङ्गितदीपमाला। मातः क्षणं स्नपयमान् तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्कर भास्करेण श्रेयस्करेण मधुपद्युतितस्करेण। प्रेमापगापयसि मज्जनमारचय्या युक्तस्मितांशु कृतभस्मविलेपनश्रीः कामाक्षि कुण्डलमणिद्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः। कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तवशङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय। साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालीकृततोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः। मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मधुनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेन। व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां गळरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय। काषायमंशुकमिव प्रकटनं दधानो माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावककटाक्षयतीश्वरोऽसौ। पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमाततस्ते कामाक्षि शून्यमुपमानमपाङ्गलक्ष्म्याः। शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामाकटाक्षसुषमा तव युक्तमेता कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम्। नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति। शैत्येन निन्दति यदन्वहमिन्दुपादा पाथोरुहेण यदसौ कलहायते च। ओष्ठप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लिवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभरपूरणलम्बमाना कालापुवाहसरणिं लभते कटाक्षः। हरे श्रीनिवास।